श्रीमद्भगवद्गीता अदचतुर्थोऽध्यायः ज्ञानयोगः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्ता मानहमव्ययम् विवस्वान् मानवे प्राह मनु ब्रवीत् एवं परम्परा प्राप्तम् इमं राजश्ययो विदुः तकाले नेहा महता योगो नष्टाः परं तप स एवायम् मया ते योगः प्रोक्तः पुरातनः भोक्तोऽसीमे सखाचेति रहस्यं हेतुदुत्तमम् अर्जुन उवाच अपारं भवतो जन्मा परम जन्माभि वस्वतः कथमेतद्विजानीयम् त्वमाधौ प्रोक्तावानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुना तान्यहं वेद सर्वाणि न त्वं वेत्था परं तपा अचोऽपि सन्ना व्यायात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवायात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युर्था तदात्मानं धर्मस्य तदात्मानम् सृजाम्यहम् पवित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय वामि युगे युगे जन्म कर्मा च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽना नीतरागाभयक्रोधः मन्मया मामुपासिताः बहवो ज्ञानतपसा पूतमद्भावमागताः ये यथा मां प्रपद्यन्ते भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्दसर्वसः काङ्क्षन्तः कर्मणाम् सिद्धिं यजन्ताय देवताः क्षिप्रम् मानुषे लोके सिद्धिर्भवति कर्म चातुर्वर्यम् मया स्पृष्टम् गुणकर्मा विभागसः మాం విద్యర్త్యయ కర్మాణిపతి నే కర్మ ఫలే స్పృహ ఇది మాం కర్మ భిన్నా సుతం కర్మ वयोऽप्यत्र मोहिताः तत्ते कर्मा प्रवक्ष्यामि यज्ञात्मा मोक्षसे सुभात् कर्मणोहापि भोधव्यम् भोधव्यम् चापि कर्मणः अकर्मण्यस्य भोधव्यम् गहना कर्मणो गतिः कर्मण्या कर्मयः पश्यत् अकर्माणि च कर्मयः त बुद्धिमान् मनुष्येषु युक्ताः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्धकर्माणां तमाहुः पण्डितम्बुधाः त्यक्त्वा कर्मा पलासङ्गं नित्या तृप्तो निराशयः कर्मण्यापि नैवा नैव किञ्चित् करोति सः चित्तात्मा, त्यक्त्वा सर्वा परिग्रहः शारीरं केवलं कुर्वन्नाप्नोति किल्बिषं यातृच्छाला सन्तुष्टः द्वन्द्वातीतो विमश्चरः तमसिद्धावसिद्धौ च कृत्वा बध्यते गतासङ्ग ङ्गस्य मुक्तस्य ज्ञानावस्थिता चेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नो ब्रह्मनाहुतं ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्मा समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञा वा परे यज्ञं सम्याग्नेषु सम्याग्नीषु जुह्वती तब्धादिषयान्यान्ये इन्द्रियाग्नेषु जुह्वति सर्वेन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मा संयामयोगाग्नो जुह्वाति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञः योग यज्ञास्तथापरे चाध्यायज्ञानयज्ञस्य यतता संश्रितव्रतः आपाने जुह्वाति प्राणं प्राणे पाणं तधापरे प्राणापानागति रुद्वा प्राणायामापरायणः अपारे नियताहराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदाः यज्ञाकल्मषः यज्ञाशिष्टामृतभुजः यान्ति ब्रह्मा सनातनम् नायं लोकस्य यज्ञस्य कुच्योन्यः कुरु सत्तमा एवं बहुविधा यज्ञ एग्ना, यज्ञः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्षसे यज्ञात् ज्ञानयज्ञः परं तपा किलम् पार्था ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षान्ति ते ज्ञानं ज्ञानीना सत्त्वदर्शिनः यज्ञात्वा पुनर्मोहम् एवं यस्यासि पाण्डवा एनाभूतान्न शेषेण लक्ष्यस्यात्मन्योमयी आपि चेदसी पापेभ्यः सर्वेभ्यः पापा सर्वं ज्ञानाप्लवेनैव ऋजिनं सन्तरिष्यसि यथा दांसि समिग्धोग्निहा भस्मसात् कुरुतेच्छुना ज्ञानाग्नि सर्वकर्माणि भस्मसाक्षात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिहा विद्यते सिद्धः कालेनात्मानि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेनाधिगच्छति आग्धानश्च तंसायात्मा न विनश्यति न्यायं लोकस्य लोकस्ति न परः न सुखं संशयात्मनः సన్యాస్త జ్ఞానా సంశయం న కర్మాని నిబద్ధంతి చిిన్న సంశయ ఆత్మంతం నిబీయాభూత జ్ఞానాసీనాత్మన చిన్వనం సంశయం యోగం అతిష్టోత్తిష్ట భారత ఓం ఓ శ్రీమద్ శ్రీమద్భగీత ఉపనిషద్ బ్రహ్మ విద్యా योगशास्त्रे श्रीकृष्णार्जुन ज्ञानयोगो नाम चतुर्दशोऽध्यायः समाप्तः ॐ शान्तिः शान्तिः शान्तिः